श्रीशुक उवाच वैदर्भ्याः तु सन्देशं निशम्य यदुनन्दनः प्रगृह्य पाणिना पाणिं प्रहसन् द्विजमब्रवीत्। श्रीभगवानुवाच तथाहमपि तच्चित्तो निद्रां नाध्यगमं निशि वेदाहं रुक्मिणा द्वेषान् ममोद्वाहो निवारितः तामानयिष्य उन्मथ्य राजन्यापशदान् मृधे मत्परामनवद्याङ्गीं एधसोऽग्ने शिखामिव उद्वाहर्षं च विज्ञाय रुक्मिण्या मधुसूदनः रथः संयुज्यतामाशु दारुकेत्याह सारथिं स चाश्वैः सैन्यसुग्रीव मेघपुष्पबलाहकैः युक्तं रथमुपानीय तस्थौ प्राञ्जलिरग्रतः आरुह्य चन्दनं शौरिः द्विजमारोप्य तूर्णगैः आनर्तादेकरात्रेण विदर्भानगमद्धयैः राजासकुण्डिनपतिः पुत्रस्नेहवशङ्गतः शिशुपालाय स्वां कन्यां दास्यन् कार्याण्यकारयत् पुरं सम्मृष्टसंसिक्त मार्गरथ्या चतुष्पथं चित्रध्वजपताकाभिः तोरणैः समलङ्कृतं स्रग्गन्धमाल्याभरणैः विरजाम्बरभूषणैः जुष्टं स्त्रीपुरुषैः श्रीमत् गृहैरगरुधूपितैः पितॄन् देवान् समभ्यर्च्य विप्रांश्च विधिवन् नृपः भोजयित्वा यथा न्यायं वाचयामास मङ्गलं सुस्नाता सुदती कन्या कृतकौतुकमङ्गला अहतां शुकयुग्मेन भूषिता भूषणोत्तमैः चक्रुः सामर्ग्यजुर्मन्त्रैः वध्वा रक्षां द्विजोत्तमाः पुरोहितोऽथर्वमन्त्रैः जुहावग्रहशान्तये हिरण्यरूप्यवासांसि तिलांश्च गुडमिश्रितान् प्रादाद्धेनोश्च विप्रेभ्यो राजा विधिविदां वरः एवं चेदिपति राजा दमघोषस्सुताय वै कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितं मदच्युद्भिर्गजानीकैः छन्दनैर्हेममालिभिः पत्यश्वसङ्कुलैः सैन्यैः परीतः कुण्डिनं ययौ तं वै विदर्भाधिपतिः समेत्याभिप्रपूज्य च निवेशयामास मुदा कल्पितान्यनिवेशने तत्र साल्वो जरासन्धो दन्तवक्रो विडोरथः आजग्मुश्चैद्यपक्षीयाः पौण्ड्रकाद्याः सहस्रशः कृष्णरामद्विषो यत्ताः कन्यां चैद्याय साधितुं यद्यागत्य हरेत् कृष्णो रामाद्यैर्यदुभिर्वृतः योत्स्यामः सहिताः सर्वे इति निश्चितमानसाः आजग्मुर्भूभुजः सर्वे समग्रबलवाहनाः श्रुत्वैतद्भगवान् रामो विपक्षीय नृपोद्यमं कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः त्वरितः कुण्डिनं प्रायात् गजाश्वरथपत्तिभिः भीष्मकन्यावरारोहा काङ्क्षन्त्यागमनं हरेः प्रत्यापत्तिमपश्यन्ति द्विजस्या चिन्तयत्तदा अहोत्रियामान्तरित उद्वाहो मेल्पराधसः नागच्छत्यरविन्दाक्षो नाहं वेद्मत्र कारणं सोऽपि नावर्ततेऽद्यापि मत्सन्देशहरो द्विजः अपि मयि अनवद्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितं मत्पाणिग्रहणे नूनं नायाति हि कृतोद्यमः दुर्भगाया न मे भ्राता नानुकूलो महेश्वरः देवी वा विमुखा गौरी रुद्राणी गिरिजा सती एवं चिन्तयति बाला गोविन्दहृतमानसा नमीलयतकालज्ञानेत्रे अश्रुकलाकुले एवं वध्वाः प्रतीक्षन्त्या गोविन्दागमनं नृप वामऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः अथ कृष्णविनिर्दिष्टः स एव द्विजसत्तमः अन्तःपुरचरां देवीं राजपुत्रीं ददर्शः सा तं प्रहृष्टवदनम् अव्यग्रात्मगतिं सती आलक्ष्यलक्षणाभिज्ञा तमपृच्छच्छुचिस्मिता आवेदयामास तस्यै सम्प्राप्तं यदुनन्दनम् उक्तं च सत्यवचनम् आत्मोपनयनं प्रति तमागतं समाज्ञाय वैदर्भी हृष्टमानसा न पश्यन्ति ब्राह्मणाय प्रियमन्यन्ननामसा प्राप्तौ श्रुत्वा स्वदुहितुः उद्वाह प्रेक्षणोत्सुकौ अभ्ययात् तूर्यघोषेण रामकृष्णौ समर्हणैः मधुपर्कमुपानीय वासांसि रुचिराणि सह उपायनान्यभीष्टानि विधिवत् समपूजयत् तयोर्निवेशनं श्रीमत् उपकल्प्य महामतिः बाह्योद्याने कुण्डिनस्य यथा योगं सुविस्तृतम् आवेद्य पूर्णं नगरं जरासन्धादिभिर्नृपैः ससैन्ययोः सानुगयोः आतिथ्यं विदधे यथा एवं राज्ञां समेतानां
यथा वीर्यं यथा वयः यथा बलं यथा वित्तं सर्वैः कामैः स्वमर्हयत्। कृष्णमागतमाकर्ण्य विदर्भपुरवासिनः आगत्य नेत्राञ्जलिभिः पपुस्तन्मुखपङ्कजम्। अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा असावप्यनवद्यात्मा भैष्म्याः समुचितः पतिः। किञ्चित् सुचरितं यन्नस्तेन तुष्टस्त्रिलोककृत् अनुगृह्णातु गृह्णातु वैदर्भ्याः पाणिमच्युतः। श्रीशुक उवाच एवं प्रेमकलाबद्धा वदन्ति स्म पुरौकसः कन्या चान्तःपुरात् प्रागात् भटैर्गुप्ताम्बिकालयं पद्भ्यां विनिर्ययौ द्रष्टुं भवान्याः पादपङ्कजं सा चानुध्यायति सम्यक् मुकुन्दचरणाम्बुजं यतवाङ्मातृभिः सार्धं सखीभिः परिवारिता गुप्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः वेत्रझर्झरहस्तैश्च वृद्धैः कञ्चुकभिस्तथा मृदङ्गशङ्खपणवां स्तूर्यभेरीश्च जघ्निरे नानोपहारबलिभिः वारमुख्याः सहस्रशः स्रग्गन्धवस्त्राभरणैः द्विजपत्न्यस्वलङ्कृताः गायन्तश्च स्तुवन्तश्च गायका वाद्यवादकाः परिवार्यवधूं जग्मुः सूतमागधवन्दिभिः आसाद्य देवसदनं धौतपादकराम्बुजा उपस्पृश्य शुचिः शान्ता प्रविवेशाम्बिकान्तिकं तां वै प्रवयसो बालां विधिज्ञा विप्रयोषितः भवानीं वन्दयाञ्चक्रुः भवपत्नीं भवान्विताम् अद्भिर्गन्धाक्षतैर्धूपैः वस्त्रमाल्यविभूषणैः नानोपहारबलिभिः प्रदीपावलिभिः पृथक् विप्रस्त्रियः पतिमतीः तथा तैः समपूजयत् लवणापूपताम्बूलकण्ठसूत्रफलेक्षुभिः तस्यै स्त्रियस्ताः प्रददुः शेषायुजुराशिषः ताभ्यो देव्यै नमश्चक्रे शेषाश्च जगृहे वधूः मुनिव्रतमथ त्यक्त्वा निश्चक्रामाम्बिकागृहात् उपकण्ठे सुरेशस्य पौलोम्याश्च निकेतनं तौ विदर्भप्रसूतानां नृपाणां कुलदेवते तदन्तिकमुपागम्य शचीं सुरपतिप्रियां चिराराधितपादाब्जां सा प्रणम्य विनिर्ययौ प्रगृह्य पाणिना धात्रीं रत्नमुद्रोपशोभिना धृतानेकातपत्राढ्या बीजच्चामरसङ्कुला तां देवमायामिव वीरमोहिनीं सुमध्यमां कुण्डलमण्डिताननां श्यामां नितम्बार्पितरत्नमेखलां व्यञ्जत्स्तनां कुन्तलशङ्कितेक्षणां शुचिस्मितां बिम्बफलाधरद्युतेः शोणायमानद्विजकुन्दकुड्मलां पदाचलन्तीं कलहंसगामिनीं सिञ्जत्क्वणन्नूपुरपादशोभितां विलोक्य वीरा मुमुहुः समागता यशस्विनस्तत्कृतहृच्छयार्दिताः यां वीक्षते नृपतयस्तदुदारहास व्रीळावलोकहृतचेतस उज्झितास्त्राः पेतुः क्षितौ गजरथाश्वगता विमूढा यात्राच्छलेन हरयेर्पयतीं स्वशोभाम् एवं शनैः प्रचलति पदपद्मकोशैः प्राप्तिं तदा भगवतः प्रसमीक्षमाणा उत्सार्यवामकरजैरलकानपाङ्गैः प्राप्तश्रियैक्षत नृपान् ददृशेच्युतं सा तां राजकन्यां रथमारुरुक्षतीं जहार कृष्णो द्विषतां समीक्षतां रथं समारोप्य सुपर्णलक्षणं राजन्यचक्रं परिभूय माधवः ततो ययो रामपुरोगमैः शनैः शृगालमध्यादिवनागहृद्धरिः।